मन्यन्ते पंडितास्तां कथितसदिशां ताण्डवे तत्त्ववादे वन्दे राम प्रसाद उदय लीलतां सद्गुरुं भास्कराः। अयमान्याः परम अर्थस्य अयं विषयः राष्ट्रीय संस्कृत संस्थानस्य एकलव्य परिसरे आयोजितस्य अस्य शास्त्रात्मक प्रशिक्षण वर्गस्य अयं यः अद्यतनीयः क्रमः वर्तते सः क्रमः वर्तते व्याकरणशास्त्रार्थ प्रदर्शनस्य। अस्मिन्नेव क्रमे दिनद्वयात् अद्य खलु तृतीयः दिवसः व्याकरणशास्त्रार्थस्य। अस्य व्याकरणशास्त्रार्थस्य कृते इदानीं मञ्चोपरि विराजमानाः सन्ति अस्माकं गुरुवः राष्ट्रीय संस्कृत संस्थानस्य राजीव गांधी परिसरस्य व्याकरण विषयकस्य आचार्याः आचार्य श्री एस.एस.एन. वोट्स् महोदयाः एवं च राष्ट्रीय संस्कृत संस्थानस्य भोपाल परिसरस्य व्याकरण विषयकस्य आचार्याः आचार्य ब्रजभूषण महोदयाः। महद्यं सौभाग्यम् अस्माकं समेषां यत् अस्मिन् शास्त्रार्थे अस्माकम् उपमञ्चे अद्य विराजमानाः सन्ति। आन्ध्रप्रदेशस्य राजमन्त्रिणः समागताः पूज्याः सुकृतिनामधेयाः परम मीमांसकाः आचार्याः श्रीराम सम्मानः एते अद्य अस्माकं शास्त्रार्थस्य प्रेक्षकरूपेण अत्र विराजमानाः सन्ति। अयि भूमध्यवासिनः अयं यः क्रमः शास्त्रार्थस्य प्रचलति एतद् अनन्तरम् अस्माकं कृते दिनद्वयमेव अवशिष्टं वर्तते। अस्य शास्त्रार्थ प्रशिक्षणवर्गस्य अन्ते भवतां भवतीनां च सर्वासां च प्रतिभागिनाम् अत्र एका परीक्षा भविष्यति। परीक्षानन्तरमेव प्रमाणपत्रं संस्थाने दास्यते। एतदर्थं मनोयोगेन एषः शास्त्रार्थः अवलोकनीयः दर्शनीयः। अयमेव क्रमः यः शास्त्रार्थस्य क्रमः अत्र अनुस्रियते तमेव आधारीकृत्य कश्चन क्रमः भवतीनां च कृते शास्त्रार्थस्य अत्र भविष्यति अन्तिमे समये। एतदर्थम् एषः यः शास्त्रार्थः इदानीं प्रचलति सः शास्त्रार्थः सश्रद्धं मनोज्ञतया च भवद्भिः अवलोकनीयः दर्शनीयः। इदानीं शास्त्रार्थस्य प्रारम्भे अस्माकं परिसरस्य साहित्य विभागस्य विभागाध्यक्षाः आचार्य सच्चिदानन्द तिवारी महोदयाः प्रार्थ्यन्ते अत्र शास्त्रार्थाय उपस्थितानां विरुतां सम्माननाय। इदानीं आचार्याः सच्चिदानन्द तिवारी महोदयाः परिसरपक्षतः आचार्याणां एतदनन्तरम् आचार्याः सच्चिदानन्द तिवारी महोदयाः परिसरपक्षतः आचार्याणां इदानीं भवतां पुरस्तात् प्रवर्तते शास्त्रार्थस्य प्रातिपदिकार्थलिंग परिमाण वचन मात्रे प्रथमा इति सूत्रमधिकृत्यैव आचार्यैः प्रायः दिनत्रयं प्रतिदिनं प्रायः न्यूनान्यूनं सार्धैकहोरा एवं रीत्या प्रायः पञ्चहोरात्मकः कालः अत्र प्रातिपदिकार्थसूत्रम् अधिकृत्य
एतैः महान् वाक्यार्थः उपस्थापितः। आचार्येभ्यः धन्यवादाः। वाक्यार्थः इति चेत् एवं रीत्या कर्तव्यम् इति छात्रैः ज्ञातमिति मन्ये। सर्वेषां कृते धन्यवादान् समर्पयामि। अस्तु, धन्यवादाः। विशिष्य भूति टीकाया स वदति अत्र किन्नां कारक विभक्तित्वं। वस्तुगत्या तद पश्यामश्चेत् भूति टीकां तदा अस्य किञ्चित् समाधानं प्राप्यते। सः वदति भाष्यकारः एवम् उक्तवान् प्रथमायाः कारक विभक्तित्वम् अतः बलीयसी, किन्तु ईदृशं यदि वाक्यं भवति पुत्रेण सह आगतस्य पितुर्धनम्, पुत्रेण सह आगतस्य पितुर्धनम्, इदानीं पितृपदात् षष्ठी प्राप्ता संबंधे तत्र क्रियायाम् अन्वयः एव नास्ति, क्रियाजनकत्वं नास्ति, अतः कारक विभक्तित्वं नास्ति, तत्र तृतीया स्यात्, अतः अप्रधान ग्रहणं कार्यम्। कथं भाष्यस्य संगतिः? तदा तत्र तैः प्रतिपादितं वस्तुतः अस्यां परिभाषायां कारक विभक्तित्वं नाम क्रियाजनकार्थ बोधक विभक्तित्वं नैव अंगीकार्यम्। अत्र कारक विभक्तित्वं किंचित् परिष्कृतम्। जादृश परंपरा संबंधेन यस्य क्रियायाम् अन्वयः तदपेक्षया न्यून परंपरा संबंधेन यस्य यस्य क्रियायाम् अन्वयः तद्बोधिका विभक्ति कारक विभक्ति। अतएव अन्ते सिद्धांत रूपेण तत्र भूति टीकायां प्रतिपादितम्। अत्र किं भवति? पुत्रः साहित्य संबंधेन पितरी गच्छति, पुनः पितुः क्रियायाम् अन्वयः तदपेक्षया लघुभूतः संबंधः पितुः। तत्र पिता धन पदार्थे, धन पदार्थः क्रियायाम्। अतः अस्य भाष्यस्य एवं संगतिः कर्तुं शक्यते। किन्तु भवेन्नाम प्रथमायाः कारक विभक्तित्वम्। इदानीं भट्टनागेशेन एकं वाक्यं दत्तं, परंपरयापि जस्य अन्वयः तस्य कारकत्वं तैः अंगीकृतम्, एवं अंगीक्रियते चेत् राज्ञः पुरुषः अस्ति इत्यत्र दूषणम्। साक्षात् क्रियान्वयित्वं कारकत्वम् आहोस्तित् परंपरया क्रियान्वयित्वम्। यदि साक्षात् क्रियान्वयित्वं तदा प्रथमान्तार्थस्य कारकत्वं न भवति। यतोहि प्रथमान्तार्थः कर्तृद्वारैव अन्वेति, न तु साक्षात् क्रियायाम् अन्वेति, तदा प्रथमान्तार्थस्य कारकत्वं नास्ति। परंपरया क्रियान्वयित्वं कारकत्वम् उच्यते चेत् राज्ञः पुरुषः अस्ति। अतएव विचारणीयम्। इदानीं किं कर्तव्यं? तदा तैः उच्यते साक्षात् क्रियान्वयित्वमेव कारकत्वम्। परंपरा मध्ये तत्र परिष्कारः क्रियते। एवम् उच्यते क्रियानिष्ठ विशेष्यता निरूपित वृत्तित्व संबंधावच्छिन्ना या प्रकारता तादृश प्रकारता समानाधिकरण जा विशेष्यता तादृश विशेष्यता निरूपित संसर्गानवच्छिन्ना जा प्रकारता तत्प्रयोजकत्वं कारकत्वम् एवं प्रतिपाद्यते। इदानीं किमस्ति? रामः पचति इत्यत्र तत्र राम पदार्थः, अग्रे कर्तृपदार्थः, अग्रे क्रियापदार्थः। तत्र राम पदार्थः अभेदेन कर्तरि, कर्ता च वृत्तित्व संबंधेन क्रियायाम्, एवञ्च क्रिया विशेष्य भूता कर्तारं प्रति, कर्तारः कर्ता क्रियां प्रति प्रकारः, किंतु राम पदार्थं प्रति सह विशेष्यः। अतः तिङर्थे प्रकारतापि अस्ति विशेष्यतापि अस्ति। एवञ्च क्रियानिष्ठा या विशेष्यता तादृश विशेष्यता निरूपिता वृत्तित्व संबंधावच्छिन्ना कर्तृपदार्थ निष्ठा या प्रकारता तादृश प्रकारता समानाधिकरणा या विशेष्यता तादृश विशेष्यता निरूपिता राम पदार्थ निष्ठा या प्रकारता सा संसर्गा अनवच्छिन्ना, यतोहि मनमते अभेदो न संसर्गः। अतः संसर्गानवच्छिन्ना प्रकारता तत्प्रयोजकत्वेन तत्र कारक विभक्तित्वमस्ति। किन्तु राज्ञः पुरुषः अस्ति इत्यत्र तु तथा नास्ति। तत्र किमस्ति? क्रियानिष्ठा या विशेष्यता तादृश विशेष्यता निरूपिता तिङर्थनिष्ठा या प्रकारता तत्समानाधिकरणा या विशेष्यता
तादृश विशेषता निरूपिता पुरुष निष्ठा या प्रकारता, तादृश प्रकारता समानाधिकरण या विशेषता, तादृश विशेषता निरूपिता राज पदार्थ निष्ठा या प्रकारता सा स्वस्वामी भाव संबंधावच्छिन्ना अस्ति। अतः तत्प्रयोजकत्वेन अनवच्छिन्ना प्रकारता इष्यते, अतः तत्र कारकत्वं नास्ति इति एवं रूपेण तत्र परिष्करणं कृतं वर्तते। अस्तु तर्हि अद्य एतावदेव अस्तु। तथैव इदमेव नास्ति खण्डितं तैः। तत्र यतोहि प्रत्यक्षं सविकल्पकं निर्विकल्पकं च भवति। शाब्दबोधस्य सविकल्पकत्वमेव अङ्गीक्रियते। भवता उच्यते शक्तिज्ञाने शब्दाश्रयत्वं भासते, उपस्थितौ भासते, शाब्दबोधः स्वरूपतः यत्किञ्चित् प्रकारकः तत्र बोधो न भवति, तर्हि कथं शाब्दबोधः? अतः शब्दाश्रयत्वेनैव आकाशस्य भानं भवति। एवञ्च तत्रापि लक्षणं गच्छेत्, तत्र इष्टं कथम् अतिव्याप्तम्। इदानीं किन्तु यदि शब्दाश्रयत्वेन आकाशस्य शाब्दबोध विषयता, तदा शब्दाश्रयः आकाशः इति वाक्यस्य का गतिः? दिधीतिकारमते यदि शब्दाश्रयत्वमपि शाब्दबोधे भासते, तर्हि शब्दाश्रयः आकाशः इति वाक्यस्य का गतिः? तदा तत्र नैयायिकैः उच्यते अत्र लक्षणः वर्तते। अत्र आकाशपदेन शब्दाश्रयः नैव वाच्यः, अपितु अष्टद्रव्यातिरिक्तद्रव्यम्, अर्थात् पृथिव्यादिकं यद्द्रव्यमस्ति आकाशं विहाय अष्टौ द्रव्याणि, तदतिरिक्तं द्रव्यं शब्दाश्रयः एवं बोधः क्रियताम्। मया अद्य अस्माकं गुरुवः सन्ति मणि द्राविड महोदयाः, तैः साकं प्रातः चर्चा कृता। अस्माभिः एवं चिन्तितं यथा सकीचकैः मारुतपूर्णरन्ध्रैः इत्यत्र विशेषणसमविव्याहारे विशिष्टवाचकपदानां विशेषणमात्रपरत्वं तथैव अत्रापि एवं कर्तुं शक्यते। यत्र केवलम् आकाशः तर्हि शब्दाश्रयः आकाशम् इति बोधः, यत्र च शब्दाश्रयः तथा तत्र आकाशमात्रस्य बोधः कर्तुं शक्यते, न किञ्चित् दूषणम् एवं प्रतिपादनं कर्तुं शक्यते। इदानीं वाच्यत्वं यद् विशेषणं तत्र पक्षधरमिश्रमते शब्दाश्रयत्वे प्रवृत्तिनिमित्तलक्षणस्य अतिव्याप्तिं वारयितुं दिधीतिकारमते इदं वाच्यत्वम् अनावश्यकमेव। तत्रापि प्रवृत्तिनिमित्तत्वं राजते, तत्र लक्षणं गच्छति चेत् तत्र अतिव्याप्तिः नास्ति, एवं प्रतिपादनं क्रियते। इदानीम् अन्यत् दलद्वयम् अस्ति। एकं दलं वाच्यवृत्तित्वं। वाच्यवृत्तित्वम् इति विशेषणं किमर्थं दीयते? मास्तु वाच्यत्वे सति वाच्योपस्थितीय प्रकारताश्रयत्वम् एतावन् मात्रं लक्षणमस्तु, वाच्यवृत्तित्वम् इति विशेषणं किमर्थम्? तदा उच्यते यथा हरिपदमस्ति, नानार्थको अयं शब्दः, अस्य शब्दस्य इन्द्रत्वं, विष्णुत्वं, कपित्वं, सर्पत्वम् इमे प्रवृत्तिनिमित्तभूताः सन्ति। प्रवृत्तिनिमित्तानि इमानि सन्ति। किन्तु हरिप्रातिपदिकस्य इन्द्रः नैव प्रवृत्तिनिमित्तम्, इन्द्रत्वं प्रवृत्तिनिमित्तं न तु इन्द्रः। इदानीम् इन्द्रोऽपि प्रवृत्तिनिमित्तं स्यात्। कुतः इति चेत् तत्र किमस्ति, वाच्यवृत्तित्वं तु आगतम्। अस्य इदं व्यावर्त्यमस्ति वाच्योपस्थितीय प्रकारताश्रयत्वम् इत्यस्य। वाच्यवृत्तित्वम् एतावन् मात्रमस्तु। तत्र वाच्यत्वे सति वाच्यवृत्तित्वम् एतावन् मात्रमस्तु। वाच्यवृत्तित्वम् इत्यस्य तल्लक्षणं तत्र व्यावर्त्यं नास्ति। किमस्ति? एकं गौतम सूत्रं वर्तते, जात्याकृति व्यक्तयस्तु पदार्थः। अत्र आकृतौ प्रवृत्तनिमित्तलक्षणं नेष्यते, तत्र अतिव्याप्तिं वारयितुम् अत्र वाच्यवृत्तित्वम् इति दलं दत्तं।
तत्र किमस्ति, यथा सामान्यतः अस्माभिः घट प्रातिपदिकस्य घटत्वावच्छिन्ने शक्ति अंगीक्रियते, किंतु नैयायिकैः उच्यते घटपदवाच्यं यथा घटत्वं घटपदार्थः तथैव आकृतिरपि वाच्या, जातिः भिन्ना आकृतिर्भिन्ना, तत्र आकृतिः नाम अवयवानां संयोग विशेषः, तत्र स्वरूपम अवयव संयोग विशेषः एव आकृतिः, तत्र लक्षणस्य अतिव्याप्तिः भवति, ताम अतिव्याप्तिं वारयितुम् अत्र वाच्यवृत्तित्वं दत्तम्। कथम इदानीं पश्यन्तु, तत्र यथा गो इति पदं वर्तते, तत्र गोपदवाच्यं तृतीयं भवति, गोत्वं गोपदार्थः आकृतिः अवयवनिष्ठः संयोग विशेषः आकृति पदार्थः, एवंच तत्र वाच्यत्वमपि अस्ति आकृतौ, किंतु वाच्यवृत्तित्वं नास्ति। कुतः इति चेत् अवयव संयोगाः अवयवेषु तिष्ठन्ति न तु तत्र व्यक्तौ इति कृत्वा गोपदवाच्य गोवृत्तित्वाभावात् तत्र आकृतेः प्रवृत्तिनिमित्तत्वं नास्ति इति प्रतिपादयन्ति। किन्तु ते वदन्ति यथा गोत्वं समवायेन गवि तिष्ठति तथैव अवयवनिष्ठः संयोग विशेषः परंपरा संबंधेन गवि तिष्ठति। स्वं संयोग विशेषः तदाश्रयाः अवयवाः तत्समवेतत्वं गवि वर्तते। अतः स्वाश्रय समवेतत्व संबंधेन आकृतेः वाच्यवृत्तित्वात् पुनरपि तत्र लक्षणस्य अतिव्याप्तिः, तदा तत्र निविष्टं साक्षात् संबंधेन वृत्तित्वम् अपेक्षते। अत्र परंपरा संबंधेन आकृतिः तिष्ठति इति कृत्वा प्रवृत्ति निमित्त लक्षणस्य तत्र अतिव्याप्तिः नास्ति इति तत्र तैः फलं दत्तम्। इदानीं वाच्योपस्थितीय प्रकारताश्रयत्वम् इति दलं किमर्थं दीयते, तदा तत्र उच्यते तैः यथा पूर्वं प्रतिपादितम् अस्माभिः हरिपदस्थले दोषः। तत्र हरिपदस्य वाच्यः अश्वोऽपि अस्ति इन्द्रोऽपि अस्ति, एवंच अश्वारूढ़ः इन्द्रः यदा भवति तस्मिन् काले इन्द्रे वाच्यत्वमस्ति, हरि प्रातिपदिक वाच्यत्वमस्ति, अथ च हरि प्रातिपदिक वाच्यः अश्वः तद वृत्तिरपि इन्द्रः भवति संयोग संबंधेन आधाराधे भाव संबंधेन, तर्हि वृत्तित्वमपि इन्द्रे अस्ति इति कृत्वा वाच्यत्वे सति वाच्यवृत्तित्वस्य इन्द्रेऽपि सत्वात् तत्र लक्षणस्य अतिव्याप्तिः भवति। एवंच अत्र तृतीयं दलं दत्तं, यदा तृतीयं दलं दीयते तदा इंद्र विशिष्टाश्वः एवं रूपेण उपस्थितिर्न जायते। हरि प्रातिपदिक जन्या जा उपस्थिति सा उपस्थिति इंद्रत्वावच्छिन्नस्य तत्र अश्वत्वावच्छिन्नस्य तादृश उपस्थिति या प्रकारता इंद्रत्वे विष्णुत्वे येषु वर्तते एवं उपस्थितिर्न जायते। अतः अत्र एवमेव एकं स्थलं दत्तं मृत्, मृत् इति पदमस्ति, तत्र कपालमपि मृत्पदवाच्यं घटोपि मृत्पदवाच्यः, उभयत्रापि मृत्पदेन वक्तुं शक्यते, वाच्यत्वम् उभयत्रापि अस्ति। एवंच घटे मृत्पदवाच्यत्वमस्ति, मृत्पदवाच्यं कपालं कपालद्वयं तद्वृत्तित्वमपि अस्ति इति कृत्वा तत्र दूषणं स्यात्। यदा तु वाच्योपस्थिति प्रकारतावत्वं दीयते तदा मृत्पदेन तत्र घट विशिष्टं कपालम् एवं रूपेण शक्तिग्रहो नास्ति, एवं रूपेण उपस्थितिर्नास्ति इति कृत्वा तत्र घटे प्रवृत्ति निमित्त लक्षणस्य अतिव्याप्तिर्न भवति। एवं प्रवृत्ति निमित्त लक्षणं तैः कृतं वर्तते, किन्तु अत्र दोषः भवति घटः इत्यत्रैव पुंस्त्वे पुंस्तत्वे वा। कथमिति चेत् घट प्रातिपदिकस्य पुंस्त्व विशिष्ट घटः वाच्यः, यथा घटे प्रकारतया घटत्वं भासते तदवत् प्रकारतया पुंस्त्वमपि भासते। एवंच घटपदवाच्यत्वं पुंस्त्वे अस्ति, घटपदवाच्य घटवृत्तित्वम् अस्ति,
घटपदजन्य उपस्थितीय प्रकारतावत्वमपि पुंस्त्वे अस्ति। अतः पुंस्त्वे घट प्रातिपदिकस्य प्रवृत्ति निमित्तत्वं स्यात्। एतदर्थम् अत्र किंचिद वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थितीय प्रकारताश्रयत्वम् इति पुंस्त्व घटत्व एतदुभय विशिष्टम्। एवं इदानीम् अतएव लक्षणान्तरम् इदानीं विधीयते। स्वविशिष्टत्वं स्वप्रवृत्ति निमित्तत्वं वैशिष्ट्यञ्च जे संबंधाः पूर्वं भवद्भिः अवगताः ते सर्वेपि आनीयाः। एकः अतिरिक्तः अत्र दीयते। किमस्ति? स्ववाच्यत्वं स्ववाच्यनिष्ठ विशेष्यता निरूपित प्रकारतावत्वं स्वप्रयोज्य धर्मिता निरूपित प्रकारता अनवच्छेदकत्वं एतत् तृतीय संबंधेन स्वविशिष्टत्वं स्वप्रवृत्ति निमित्तत्वम् इति प्रवृत्ति निमित्त लक्षणं क्रियते। इदानीं घट प्रातिपदिकस्य शक्ति ज्ञानं किंचित भिन्नं क्रियते। घट प्रातिपदिकं घटत्वावच्छिन्ने पुंस्तत्वावच्छिन्ने पुंस्त्वे च सक्तम् एवं रूपेण शक्तिग्रह। एवं यदा शक्तिग्रह भवति तदा पश्यन्तु स्ववाच्यत्वं सर्वत्र अस्ति। घटत्वे घटे पुंस्त्वे पुंस्तत्वे स्ववाच्यत्वम् अस्ति। स्ववाच्यनिष्ठ विशेष्यता निरूपित प्रकारतावत्वं कुत्र कुत्र अस्ति? इदानीं घटत्वे पुंस्तत्वे च न तु पुंस्त्वे। उपस्थिति काले स्वातन्त्र्यमस्ति, पुंस्त्वे नास्ति। पुनः तृतीयः संबंधः वर्तते स्वप्रयोज्य धर्मिता निरूपित प्रकारता अनवच्छेदकत्वं। यथा भवद्भिः विदितमिदं धर्मिता सर्वाः विशेष्यताः धर्मिता पदवाच्यतां न भजन्ते। सावच्छिन्ना विशेष्यता एव धर्मिता पदवाच्या भवति। सर्वाः विशेष्यताः नैव धर्मिता अपितु सावच्छिन्ना विशेष्यता एव धर्मिता। यथा केवलं घटः इति उच्यते तदा घटत्वं प्रकारः, घटः विशेष्यः। घटत्वे प्रकारता, घटे विशेष्यता, सा विशेष्यता यत्किंचित् धर्मावच्छिन्ना नास्ति, अतः विशेष्यता एव न धर्मिता। यदा नीलो घटः इति वाक्यम् उच्यते तदा नील पदार्थः प्रकारः, घटः विशेष्यः, घटनिष्ठा विशेष्यता, नीलनिष्ठा प्रकारता एवंच नील पदार्थ निष्ठ प्रकारता निरूपित घटनिष्ठाया विशेष्यता सा घटत्वावच्छिन्ना, अतः धर्मावच्छिन्ना विशेष्यता, अतः सा विशेष्यता धर्मिता उच्यते। प्रकृतेपि इदानीं यद्यपि शक्तिग्रहे घटोपि विशेष्यः पुंस्त्वमपि विशेष्यभूतम् उपस्थितौ अपि तथैव, किन्तु शाब्दबोधस्तु विशिष्टस्यैव। पुंस्त्व विशिष्ट घटस्य शाब्दबोधः। एवंच स्वप्रयोज्य धर्मिता घटनिष्ठैव न तु पुंस्त्वनिष्ठा। तादृश धर्मिता निरूपिता प्रकारता तत्र पुंस्त्वे, तादृश प्रकारता अवच्छेदकत्वं पुंस्तत्वे, अनवच्छेदकत्वं घटत्वे। अतः घटत्वे लक्षणमिदं गच्छति। इदानीं पश्यन्तु, एकः संबंधः स्ववाच्यत्वं, द्वितीयः संबंधः स्ववाच्यनिष्ठ विशेष्यता निरूपित प्रकारतावत्वं, तृतीयः संबंधः तत्र स्वप्रयोज्य धर्मिता निरूपित प्रकारता अनवच्छेदकत्वम्। इदानीं स्ववाच्यत्वमिति विशेषणं पूर्वोक्तं ज्ञेयम् आकाशपदस्थले यदि तन्मते। द्वितीयस्य संबंधस्य दानात् पुंस्त्वे इदं लक्षणं न अतिव्याप्तं। कुतः इति चेत् द्वितीयः संबंधः अस्ति स्ववाच्यनिष्ठ विशेष्यता निरूपित प्रकारतावत्वम्। अत्र वाच्यत्वं नाम उपस्थिति विषयत्वम्। एवंच उपस्थितौ पुंस्त्वं न प्रकारः अपितु विशेष्यभूतम्, अतः तत्र प्रकारतावत्वं नास्ति इति कृत्वा पुंस्त्वे लक्षणस्य अतिव्याप्तिर्नास्ति। तृतीय संबंधदानेन पुंस्तत्वे नातिव्याप्ति। कुतः इति चेत् स्वप्रयोज्य धर्मिता निरूपित प्रकारता अनवच्छेदकत्वं नास्ति। तत्र तु घट प्रातिपदिक प्रयोज्या धर्मिता घटनिष्ठा धर्मिता, तादृश धर्मिता निरूपिता प्रकारता पुंस्त्वनिष्ठा,
तादृश प्रकारतावच्छेदकत्वमेव अनवच्छेदकत्वं नास्ति इति कृत्वा पुंस्तत्वस्य पुंस्त्वस्य च अत्र प्रवृत्तिनिमित्तत्वं न भवति ईदृशं लक्षणं तत्र कृतं वर्तते। किन्तु ईदृशे लक्षणे अङ्गीक्रियमाणेपि राजपुरुषः इत्यत्र दूषणं भवति। तत्र अत्र प्रवृत्तिनिमित्तद्वयम् अङ्गीक्रियते वैयाकरणैः। एकं राजत्वम् अपरञ्च पुरुषत्वम्। राजत्वे अव्याप्तमिदं लक्षणं कुतः इति चेत् स्ववाच्यत्वम् अस्ति, राजत्वेपि अस्ति। स्ववाच्य तत्र राजपदार्थः तादृश पदार्थनिष्ठ विशेष्यता निरूपित प्रकारतावत्वमपि अस्ति, किन्तु तृतीयः सम्बन्धः नास्ति। यतो हि स्वं राजपुरुष इति प्रातिपदिकं तत्प्रयोज्या धर्मिता पुरुषनिष्ठा। यतो हि राजविशिष्टः पुरुषः इत्येव बोधः, धर्मिता पुरुषनिष्ठा। तादृश धर्मिता निरूपिता प्रकारता राजपदार्थनिष्ठा। तादृश प्रकारतावच्छेदकत्वमेव राजत्वे अस्ति, अनवच्छेदकत्वं तु पुरुषत्वे। अतः पुरुषत्वं प्रवृत्तिनिमित्तं भवति, राजत्वं प्रवृत्तिनिमित्तं न भवति। अतः अत्र दूषणं समायाति इति कृत्वा किं कृतं तत्र टीकाकृतिभिः, तत्र किञ्चित् तृतीय संबंधे परिवर्तनं कृतम्। इदानीं लक्षणम् अन्यत् क्रियते, प्रातिपदिक विशिष्टत्वं प्रवृत्तिनिमित्तत्वं, वैशिष्ट्यञ्च स्ववाच्यत्वं, स्ववाच्यनिष्ठ विशेष्यता निरूपित प्रकारतावत्वं, स्वविशिष्ट प्रकारतानवच्छेदकत्वं। स्वविशिष्टा या प्रकारता तादृश प्रकारता अनवच्छेदकत्वम् इति लक्षणं क्रियते। एवञ्च इदानीं तत्र वैशिष्ट्यञ्च स्वप्रयोज्य धर्मिता निरूपितत्वं, स्वनिष्ठ शक्ति ज्ञानाधीन उपस्थितीय संसर्गत्वा अप्रयोज्य संसर्गता निरूपितत्वं। किं भवति? नीलो घटः इत्यत्र पश्यन्तु, नीलस्य घटस्य परस्परम् अभेद संबंधः, अभेदे संसर्गता वर्तते। सा संसर्गता उपस्थिति काले नास्ति। यतो हि नील पदार्थस्य पृथक् उपस्थितिः, घट पदार्थस्य पृथक् उपस्थितिः। तर्हि अभेदे जा संसर्गता सा उपस्थितीय संसर्गता अप्रयोज्या, प्रयोज्या नास्ति। प्रकृते किमस्ति? राजपुरुषः इत्यत्र विशिष्टे शक्ति एकार्थी भावः, उपस्थितिरपि विशिष्टस्य, बोधोपि विशिष्टस्य। अतः उपस्थितिया या संसर्गता तत्प्रयोज्या एव संसर्गता, तन्निरूपिता अत्र प्रकारता भवति। अस्माभिः किमिष्यते? तत्र स्वप्रयोज्य धर्मिता निरूपितत्वं तु अस्ति प्रकारतायां, राजत्वनिष्ठ प्रकारतायां स्वप्रयोज्य धर्मिता निरूपितत्वम् अस्ति, किन्तु स्वं राजपुरुष इति प्रातिपदिकं, तन्निष्ठा शक्ति राज विशिष्ट पुरुष निरूपिता शक्ति। तादृश शक्तेः यद् ज्ञानं तादृश ज्ञानाधीना उपस्थितिः राज विशिष्ट पुरुषस्य उपस्थितिः। तादृश उपस्थितिया संसर्गता स्वस्वामी भाव संबंधते, तत्प्रयोज्या एव संसर्गता भवति। यतो हि संबंधः शक्त्या तत्र उपस्थापितः। एवञ्च संसर्गत्वा अप्रयोज्या संसर्गता नास्ति। तादृश संसर्गता निरूपितत्वं प्रकारतायां नास्ति इति कृत्वा एक सत्वेपि द्वयं नास्ति इति कृत्वा तत्र विशिष्टा प्रकारता न भवति। विशिष्टा प्रकारता काचित् उदासीना, तदवच्छेदकत्वं कुत्रचित् उदासीने धर्मे, अनवच्छेदकत्वं राजत्वे अस्ति इति कृत्वा अत्र लक्षणस्य समन्वयो भवति। एवं तत्र लक्षण समन्वयः कृतः, किन्तु एकत्र दूषणं समायाति एव पदस्थले। एव इति पदमस्ति, अत्र किं क्रियते? यद्यपि एव पदस्य अन्ययोग व्यवच्छेदः अर्थः, किन्तु विशिष्टे शक्तिः नाङ्गीक्रियते। विशिष्ट बोधः पदान्तर समविभ्यारेण जायते। यतो हि अन्य योग व्यवच्छेदः इत्यस्य अन्यः भिन्नः, तस्य योगः अन्य योगः, तस्य व्यवच्छेदः अभावः। सर्वत्रैव अन्यस्य कस्यचित् योगो वर्तते, तदभावो नास्ति। अतः पदार्था अप्रसिद्ध्या विशिष्टे शक्तिः नाङ्गीक्रियते।
अपितु अन्य योगे व्यवच्छेदे खंडसः शक्ति इति अभिधीयते। विशिष्ट बोधस्तु पदांतर संविभ्यारेण जायते। यथा अन्य योग व्यवच्छेद इति समुदितस्य बोधः तत्र न भवति, भवति यदा पदांतरस्य संविभ्यारः। यतोहि यथा कश्चनपि अस्ति भेदस्तु केवलान्वयी, तत्र अन्यस्य योगः अस्त्येव, योगाभावः सामान्येन नास्ति, विशिष्य किमपि तत्र उपादेयं, तदा तस्य सम्बन्धाभावः वक्तुं शक्यते इति। यथा पार्थ एव धनुर्धरः, अत्र पार्थ प्रतियोगिकः यः कश्चन करणादि, तस्य करणादेः तादात्म संबंधेन अभावः धनुर्धरे प्रतिपाद्यते। साक्षात् उच्यते अन्य संबंधाभावः, तदा वक्तुं न शक्यते। एवञ्च एव पदस्थले अन्य योगः व्यवच्छेदः, अन्य योगत्वं व्यवच्छेदत्वं एतद्द्वयमपि प्रवृत्ति निमित्तम्। अतएव नागेश मते प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशेन अत्र प्रथमा विभक्तिर्जायते। अत्र लक्षणं न संघटते। कुतः इति चेत् तत्र प्रातिपदिक विशिष्टत्वं प्रवृत्ति निमित्तत्वम् एव प्रातिपदिक वैशिष्ट्यं व्यवच्छेदत्वे अस्ति, अन्य योगत्वे नास्ति। कुतः इति चेत् स्ववाच्यत्वम् इदं तु अस्ति, स्ववाच्य अन्य योग पदार्थ तन्निष्ठ विशेष्यता निरूपित प्रकारतावत्वमपि अन्य योगत्वे वर्तते, व्यवच्छेदत्वेपि अस्ति। किन्तु तत्र स्वनिष्ठ शक्ति ज्ञानाधीन उपस्थितीय संसर्गता अप्रयोज्य संसर्गता निरूपितत्वम् अपेक्षते इदानीं। तत्तु न भवति। कुतः इति चेत् यदा बोधः भवति विशिष्टस्य बोधः, तत्र स्वप्रयोज्य धर्मिता व्यवच्छेद निष्ठा धर्मिता, तादृश धर्मिता निरूपिता प्रकारता अन्योग निष्ठा प्रकारता, सा प्रकारता संबंध द्वेन विशिष्टा। यतो हि स्वप्रयोज्य धर्मिता निरूपितत्वमपि अस्ति। उपस्थिति काले तत्र अन्य योग व्यवच्छेदस्य जः संबंधः, स संबंधः उपस्थिति काले नास्ति, शाब्दबोधे आगच्छति। एवञ्च एव पदनिष्ठ शक्ति ज्ञानाधीन उपस्थितीय संसर्गत्वा अप्रयोज्य संसर्गता निरूपितत्वमपि अस्ति अन्य योग निष्ठ प्रकारतायाम्। एवञ्च विशिष्टा प्रकारता लब्धा, तादृश प्रकारतावच्छेदकत्वमेव अस्ति, अनवच्छेदकत्वं नास्ति। अतः अन्य योगत्वे प्रवृत्ति निमित्तस्य लक्षणं न संघटते इति दूषणं दत्तम्। तदर्थम् अन्ते किं कृतं? स्वेतर पद प्रतिपाद्यतावच्छेदक धर्मानवच्छिन्ना प्रकारता ग्राह्य। स्वेतर पद प्रतिपाद्यता अवच्छेदक धर्म अनवच्छिन्ना प्रकारता। अत्र किं भवति? अन्य योग निष्ठा या प्रकारता, सा प्रकारता तत्र अन्यदपि किंचित पदम अपेक्षते शाब्दबोध काले। अतः यथा इतर पदम पार्थ इति पदम तत् प्रतिपाद्यो अर्थः पार्थ, प्रतिपाद्यता पार्थ निष्ठा, प्रतिपाद्यता अवच्छेदकः पार्थत्वं, परंपरया तदवच्छिन्नैव प्रकारता सर्वदा भवति। केवलम एव पदेन बोधः क्वापि न क्रियते, अवश्यमेव किंचित पदम तत्र अपेक्षते। अतः विशिष्टा प्रकारता न भवति। अतः तादृश प्रकारतानवच्छेदकत्वम् अन्ययोगत्वे वर्तते। अतः अन्ययोगत्वमपि प्रवृत्ति निमित्तं भवति इति कृत्वा तत्र लक्षणस्य समन्वयः क्रियते। एवञ्च नागेश मते प्रवृत्ति निमित्तं तदाश्रयस्य प्रातिपदिकार्थः इति प्रातिपदिकार्थ लक्षणं कृतम्। इदानीम् एकः विचारः अन्ते अवशिष्यते, केवलं 10 निमेषेषु प्रायेण क्रियते। तत्र अस्य सूत्रस्य विषये यद् भवन्तः जानन्ति, कारक प्रकरणे द्विधा विभक्तिः अवलोक्यते। कारक विभक्तिः उपपद विभक्तिश्च। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रेण विधीयमाना प्रथमा विभक्तिः कारक विभक्ति अस्ति, उपपद विभक्तिर्वा अस्ति इति कश्चन विचारः समायाति। तत्र भट्टोजि दीक्षित प्रभृतयः प्राचीनाः मौनम् आकलयन्ति। उपपद विभक्तित्वं कारक विभक्तित्वं वा न किमपि वर्णयन्ति। किन्तु
यदा शेषे षष्ठी इति सूत्रस्य व्याख्यानम् अवलोक्यते तदा कारक विभक्तित्वं तैः नाङ्गीकृतमिति प्रतीयते। शेषे षष्ठी इति सूत्रस्य वृत्तौ लिखति भट्टोजी दीक्षितः कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामी भाव संबंधः शेषः तर्हि कारकात् पार्थक्येन प्रातिपदिकार्थस्य उपादानं कृतं तन्मध्ये तस्य उपादानं न कृतं अतः प्रतीयते। अन्यदपि किञ्चित् कारणमस्ति। विशिष्य कारक विभक्तित्वं तत्र व्यवहारः भवति। पाणिनिना किं कृतं कारके इति कश्चन अधिकारः कृतः तस्मिन् अधिकारे कारक संज्ञा विधायकानि तद विशेष संज्ञा विधायकानि बहूनि सूत्राणि प्रणीतानि यथा कर्तुरीप्सितमं कर्म साधकतमं करणं तत्र बहुविधाः संज्ञाः तत्र लसन्ति। विशिष्य 6 संज्ञाः तत्र सन्ति। कर्तृसंज्ञा, कर्म संज्ञा, करण संज्ञा, संप्रदान संज्ञा, अपादान संज्ञा, अधिकरण संज्ञा। ताः संज्ञाः अधिकृत्य पुनः अनभिहिते इति सूत्रम् अधिकृत्य कर्मणि द्वितीया कर्तृकरणयोः तृतीया इत्यादिभिः वचनैः विभक्तयः विहिताः सन्ति। ताः विभक्तयः एव कारक विभक्तयः इति सामान्येन ज्ञायन्ते। प्रथमा तथा नास्ति। तत्र प्रातिपदिकार्थ संज्ञां विधाय कारके प्रातिपदिकार्थे प्रथमा पाणिनिना नैव कृता। यद्यपि अनभिहिताधिकारे प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा संबोधने च इति सूत्रद्वयमपि अस्ति। पूर्वम् अनभिहिते कर्मणि द्वितीया एवं निरूपणं कृत्वा अन्ते प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा संबोधने च प्रथमा विभक्त्यर्थम अभिधाय पुनः शेषे षष्ठीति सूत्रेण षष्ठ्या अभिधानं पाणिनिना कृतम्। अतः तत्र संशयो भवति प्रथमायाः कारक विभक्तित्वम् अस्ति न वा। तत्र भट्टनागेशः नव्यवैयाकरणः अस्पष्टतया ब्रूते अस्यापि कारक विभक्तित्वम्। इदमपि सूत्रं क्रियायोगे प्रवर्तते। अतः यत्र क्वापि क्रिया नास्ति तत्र अस्ति इति क्रिया भवत्येव। एवञ्च क्रियायोगे प्रवर्तमानत्वात् अस्यापि प्रथमा विभक्तेः कारक विभक्तित्वम् अस्ति। अथवा अग्रेपि उक्तं क्रियाजनकार्थबोधकत्वेन ऐसा कारक विभक्ति। अर्थात जो ही प्रथमान्तार्थः सोपि क्रियाजनकः क्रियाजनकत्वमेव कारकत्वम् अतः कारकबोधकत्वं प्रथमायाः अस्तीति कृत्वा इयमपि प्रथमा विभक्तिः कारक विभक्तिः अस्याः अस्य विभक्त्यर्थस्य क्रियायाम् अन्वयो भवति। यद्यपि साक्षात् अन्वयः नास्ति परंपरया अन्वयः जायते। यथा रामः पचति इत्यत्र राम पदार्थः प्रथमान्तार्थः सच पदार्थः तिङर्थे कर्तरि अभेदेन अन्वेति। कर्तुश्च वृत्तित्व संबंधेन पाकक्रियायाम् अन्वयः एवञ्च पाकक्रियायाम् अन्वयस्य सत्वात् क्रियान्वयित्वं क्रियाजनकत्वम् अस्तीति कृत्वा तत् परंपरया अस्ति। किन्तु परंपरायामपि किञ्चित् वैलक्षण्यं तैः कृतं प्राचीनैः। अन्यथा अग्रे चर्चां कुर्मः। एवञ्च तत्र क्रियाजनकार्थबोधक विभक्तित्वेन अस्याः अपि कारक विभक्तित्वं नागोजी भट्टेन अङ्गीकृतं। तत्र किं प्रमाणम् इति कृत्वा सः नागोजी भट्टः सह युक्ते अप्रधाने इति सूत्रस्थं भाष्यम् अवतारयति। भगवान् भाष्यकारः तत्र वदति सह युक्ते अप्रधाने इति सूत्रे अप्रधानग्रहणं किमर्थं मास्तु अप्रधानग्रहणं। तदा फलं तत्र वदति अप्रधानग्रहणं यदा क्रियते तदा अप्रधानवाचकादेव तृतीया भवति। अप्रधानग्रहणं नास्ति तदा प्रधानवाचकादपि तृतीया स्यात्। यथा पुत्रेण सह पिता आगतः अत्र पितुः प्राधान्यं पुत्रस्य अप्राधान्यं। साक्षात् क्रियान्वयित्वं प्राधान्यं पार्ष्टिक क्रियान्वयित्वम् अस्ति इति कृत्वा पुत्रस्य अप्राधान्यम्। एवञ्च अप्रधानवाचकात् तृतीया भवति। प्रधानवाचकात् या विभक्तयः प्राप्ताः ताः विभक्तयः तत्र जायन्ते। एवञ्च तत्र प्रथमा प्राप्ता प्रथमा भवति। एवञ्च पुत्रेण सह
पिता आगतः इति वाक्यस्य साधुत्वं भवति। यदि अप्रधाने इति ग्रहणं न क्रियते तदा यथा अप्रधानवाचकात् पुत्रशब्दात् तृतीया भवति तथैव प्रधानवाचकादपि पितृपदात् तृतीया विभक्ति स्यात् इत्याशंक्य पुनः उक्तं नैव भवति। प्रथमा बाधिका भविष्यति उपपद विभक्तेः कारक विभक्तिर्बलीयसी प्रथमायाः कारक विभक्तित्वं तत्र भाष्यकृता प्रोक्तम्। एवञ्च कारक विभक्तित्वेन प्रथमा बाधिका, अतः भाष्यकारोऽपि प्रथमायाः कारक विभक्तित्वं मन्यते इति कृत्वा इयमपि कारक विभक्तिः इति भट्टनागेशः वदति। किन्तु अत्र नहीं किमपि न वदन्ति तत्र प्रायः न वदन्ति न किमपि न अत्र